अथ तन्त्रोक्तं देवि सूक्तं नमो देवे महादेवे शिवाय सततं नमः नमः प्रकृतिभद्राय नियतः प्रणतः स्माताम् रुद्राय नमो नित्याय गौरधात्रे नमो नमः ज्योतिस्नानि च दुरूपेणि सुखाय सततं नमः कल्याणि प्रणतायां विरथे सिद्धे कुरु नमो नमः नैरते भूभृतां लक्ष्मे सर्वाणि ते नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिणि ख्यात्याय तथैव कृष्णाय धूम्राय सततं नमः अतिसौम्या अतिरौद्रेणतास्ते नमो नमः नमो जगत्प्रतिष्ठाय देवे कृते नमो नमः या देवी सर्वभूतेषु विष्णुमायेऽधिशब्दितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु शुद्धारूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थितः नमस्तस्ये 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थितः नमस्तस्ये नमस्तस्ये
namastase, namastase, namo namaha, yadevi sarvabhutesu, matrirupena sansthitah, namastase, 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 namo namaha, yadevi sarvabhutesu, bhrantirupena sansthitah, namastase, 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 namo namaha, indriyanam adhishtatri, bhutanam chakileshvyah, bhuteshu satatam tasye vyapi devye namo namaha, chitirupena yakrit smit, metat vyaptya sita jagat, namastashe, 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 namo namaha.